वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां स्वागतमस्ति। अहं पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बघोलायां व्याकरण विभागे सहायक आचार्य रूपेण अध्यापयामि। अद्य भवतां कृते परमलघुमञ्जुषा ग्रन्थे समासादिवृत्त्यर्थमधिकृत्य अध्यापयिष्यामि। तत्र समासादिवृत्त्यर्थनिरूपणे अयं द्वितीयः पाठः भवति, अन्तिमश्च अस्य ग्रन्थस्य। अत्र प्रतिपाद्यत्वेन मुख्याः अंशाः ये वर्तन्ते ते व्यपेक्षावादखण्डनम्, एकार्थीभावसमर्थनं। तत्र एकार्थीभावसमर्थने भाष्यादिप्रमाणम् एतत् सर्वम् अद्य मुख्यांशत्वेन भवतां कृते पाठ्यते। इतः प्राक्तन पाठे भवद्भिः अधीतं तत् संक्षेपेण स्मारयामि। तेन विषयस्य दृढीकरणं च भविष्यति भवतां। किञ्च अस्मिन् पाठे वक्ष्यमाणेनापि पूर्वापर्यसङ्गतिः का इत्यपि ज्ञातं भविष्यति। तत्र पूर्वस्मिन् पाठे परार्थाभिधानं वृत्तिरिति वृत्तिस्वरूपं निरूप्य इयञ्च वृत्तिः कृत्तद्धित समास एकशेष सनाद्यंत धातु रूप पंचस्वपि वर्तते। इयं जहत्स्वार्था भेदेन द्विविधा भवति। तत्र अवयवार्थ निरपेक्षत्वे सति समुदायार्थ बोधिकात्वं जहत्स्वार्थात्वं, अवयवार्थ संवलित समुदायार्थ बोधिकात्वं अजहत्स्वार्थात्वं इति निरूपितम्। प्रत्येकम् उदाहरणं तावत् रथन्तरं नाम सामभेदः, शुश्रूषा नाम सेवा इति पूर्वस्याः उदाहरणं भवति। राजपुरुष इत्यादौ तु अन्त्यावृत्तिः वर्तते। समासादि पंचसु वृत्तिषु या विशिष्टा शक्तिः सा एकार्थीभावरूपा इति शाब्दिकाः कथयन्ति। एकार्थीभावापेक्षया व्यपेक्षा स्वीकारे तु धवखदिरौ, निष्कौशाम्बिः, गोरथो इत्यादिषु साहित्य क्रांत्य युक्ताद्यर्थाः वाचनिका वाच्याः इत्याशयः। अथैतस्मिन् व्यपेक्षायां सामर्थ्ये योऽसौ एकार्थीभावः, एकार्थीभावकृत विशेषः सः वक्तव्यः इति समर्थसूत्र भाष्यात् लभ्यते। एवञ्च समर्थसूत्र भाष्यं प्रमाणीकृत्य अस्माभिः वृत्तिषु एकार्थीभावः स्वीक्रियते। तद्विपरीततया व्यपेक्षावादिनः नैयायिकाः मीमांसकाश्च समासे न कापि विशिष्टा शक्तिः इति अभिप्रयन्ति। ते इत्थं कथयन्ति, राजपुरुष इत्यादौ राजपदादेः सम्बन्धिनी लक्षणयैव राजसम्बन्धवदभिन्नः पुरुषः इति बोधः जायते। अतएव राज्ञः पदार्थ एकदेशत्वात् तत्र रिद्धस्य इत्यादि विशेषण योगो न भवति। पदार्थः पदार्थेन अन्वेति न तु तदेकदेशेन इति न्यायात्। सविशेषणानां वृत्तिर्न वृत्तस्य विशेषण योगो न इति न्यायोपि तदर्थपर एव इति प्रतिपादितमासीत्। तत्रैव व्यपेक्षावादिना इदमपि प्रतिपादितं यत् पंकजशब्दवत् इति दृष्टान्तेन समासे शक्त्यङ्गीकारः अनावश्यकः, लक्षणया एव तत्र निर्वाहसंभवात्। परन्तु सममेव तेन प्रतिपादितं यत् पंकजशब्दवत् शक्तिस्वीकारः अन्यत्र राजपुरुषादिवृत्तौ अनपेक्षितः। इत्थं दृष्टान्त दार्ष्टान्तिकयोः वैषम्यं स्पष्टमेव इति तत्र अस्माभिः निरूपितं। तत्र पंकजादि शब्देषु समुदायशक्त्यैव बोधः इति कृत्वा तत्र शक्तिः स्वीक्रियते चेदपि राजपुरुषादिषु न स्वीकर्तव्या इति दृष्टान्त दाष्टान्तिकयोः वैषम्यं तत्र प्रकटितं। ततः अग्रे व्यपेक्षावादि मतखण्डनाय ग्रन्थकारेण प्रयुक्तयुक्तीनां विचारः अत्र क्रियते। एवञ्च पाठेऽस्मिन् मुख्यांशाः यथा आदावेव सूचिताः व्यपेक्षावाद निराकरणम्, एकार्थीभाव समर्थनं। तत्र एकार्थीभाव समर्थने यानि प्रमाणानि तानि कथ्यन्ते इत्थम्। अधुना व्यपेक्षावादस्य क्रमेण खण्डनं क्रियते। एतावत् पर्यन्तं संग्रहेण
समासे विशिष्टा शक्तिः न स्वीक्रियते इति वदतां व्यपेक्षावादीनां पूर्वपक्षम् अनुदितं सम्प्रति तत्खण्डनाय याः युक्तयः ग्रन्थे प्रदर्शिताः ग्रन्थकारेण ताः स्वीकृत्य विवेचनं कुर्मः। समासे विशिष्टशक्तेः अस्वीकारे विशिष्टस्य अर्थवत्वं न स्यात्, ततः प्रातिपदिकत्वं न स्यात्, अर्थवत एव शब्दस्य प्रातिपदिकसंज्ञा विधानात्। अर्थवत् सूत्रस्य भाष्यमपि उक्तार्थे प्रमाणं वर्तते। तत्र भाष्ये अर्थवदिति किम्, अर्थवतां समुदायोऽनर्थकः दशदाडिमानि षडपूपाः कुण्डमजाजिनम् इति प्रत्युदाहृतम्। अत्र अर्थवतां पदानां समुदाये प्रत्येकं पदस्य अर्थवत्वेपि समुदायस्य निरर्थकतया तत्र प्रातिपदिक संज्ञा वारणार्थम् अर्थवदिति पदम्। एवञ्च समुदाय व्यावृत्तये अर्थवदिति उक्तं भाष्यकृता। समासे शक्य स्वीकारे राजपुरुषपदयोः त्वन्मते प्रत्येकम् अर्थवत्वेपि समुदाये शक्त्यभावात् समुदाय अनर्थक्याच्च तुल्यन्यायात् दशदाडिमानि इत्यादिवत् प्रातिपदिकत्वं न स्यात् इति अनया रीत्या एका युक्तिः वर्तते। तद्द्वारा समासे शक्तिः स्वीकार्या। अतः परं नैयायिकः किं कथयति इत्युक्ते समुदाय अनर्थक्याद् अर्थवद धातुर प्रत्यय प्रातिपदिकम् इति सूत्रेण प्रातिपदिक संज्ञा मा भवतु, किन्तु कृत्तद्धित समासाश्च इति सूत्रेण समासस्य प्रातिपदिक संज्ञा उक्तैव, तेन प्रातिपदिक संज्ञा समासस्य भवेत्। अतः भवदुक्त दोषः अस्मन्मते अपि नास्ति इत्युक्ते अत्र वैयाकरणः पुनः कथयति तं प्रति दूषयति। कृत्तद्धित समासाश्च इति सूत्रे समासपदेन नियमः क्रियते। कः सः नियमः इत्युक्ते अर्थवत् समुदायानां समासग्रहणं नियमार्थम् इत्यादि वाक्येन भाष्यकृता तत् प्रतिपादितम्। अनेन अन्येन सूत्रेण सिद्धे सति यस्य पुनः विधानं तस्यैव नियमार्थता न्याय्या अस्य पदस्य नियमार्थता भाष्यकारेण प्रतिपादिता। नाम अर्थवदिति पदस्य अस्मन्मते भाष्यकारस्यैव परमप्रामाण्यात् कृत्तद्धित समासाश्च इति सूत्रे समासग्रहणं नापूर्वं समासपदेषु प्रातिपदिक संज्ञा विधायकम्। अतएव राज्ञः पुरुषः देवदत्तः पचति मूलकेन उपदंशम् इत्यादौ वाक्ये अर्थवत् समुदाये न प्रातिपदिक संज्ञा। अत्र राज्ञः पुरुष इत्यादौ वाक्ये नैयायिकैरपि शक्तिः नाङ्गीक्रियते, अतः अर्थवत्वाभावात् प्रातिपदिकत्वं न भवत्येव। किन्तु मूलकेन उपदंशम् इत्यत्र कृत्तद्धित समासाश्च इति सूत्रेण प्रातिपदिक संज्ञा प्राप्नोति इति दोषान्तरम् उक्तम्। तेषां मते अर्थवदिति पदं पूर्वसूत्रात् नानुवर्तते, अतः कृद्ग्रहणे गतिकारक पूर्वस्यापि ग्रहणमिति परिभाषया मूलकेन उपदंशम् इत्यत्रापि वाक्ये प्रातिपदिक संज्ञा प्राप्नोति, अतः समासे विशिष्टा शक्तिः आश्रयणीया एव, तेनैव प्रातिपदिक संज्ञायाश्च सिद्धिः। तत्र समासे शक्तिः भवति विशिष्टा शक्तिः इति एकार्थीभाववादिभिः उच्यते। तैस्तु समासे न काचित् शक्तिः इति यदुच्यते तस्य अधुना निरासः क्रियते अस्माभिः। समासे विशिष्ट शक्य स्वीकारे शक्यार्थस्यैव अभावात् शक्य संबंधरूप लक्षणायाः असंभव एव। अतः लाक्षणिक अर्थवत्वस्यापि अभावात् कथमपि अर्थवत्ता निश्चयाभावात् प्रातिपदिक संज्ञाभावे अपदं न प्रयुञ्जीत इति भाष्यकार इष्ट्या स्मृत्युक्त निषेधेन च समासपदानां प्रयोग एव न स्यात् इति अपरः दोषः। अधुना समासे प्रातिपदिकत्व उपपादनाय प्रस्तावित उपायान्तरस्य निरासः क्रियते। तत्र नैयायिकैः समासे शक्तिं नैयायिकः समासे शक्तिं अस्वीकुर्वन्नेव प्रकारान्तरेण समासे पदत्व साधनाय प्रवर्तते। स किं कथयति इत्युक्ते अर्थवदधातुर प्रत्ययः प्रातिपदिकं कृत्तद्धित समासाश्च इति सूत्रद्वयेन प्रातिपदिक संज्ञा विहिता। तत्स्थाने
तिप्तझि इत्यत्र ति इत्यारभ्य सोत्समोष्टाभ्यां इत्यादि सूत्रेण ज्ञोस्सु इति यत् सूत्रे पठितं तत्र इत्यत्र पकारपर्यन्तं तिप् इति भाष्यादृतं प्रत्याहारम् आश्रित्य तद्भिन्नस्य अतिप्रातिपदिकम् इति न्यासेन सुबन्त तिङन्त भिन्नस्य प्रातिपदिक संज्ञा विधातुं शक्या। ततः समासश्च इति न्यासान्तरमपि करणीयम्। समासस्यापि तिङन्त सुबन्त भिन्नत्वात् आद्येनैव न्यासेन प्रातिपदिक संज्ञा सिद्धौ न्यासान्तर आरम्भः नियमार्थः भवति। अतः गुरुभूतेन सूत्रद्वयकरणेन किमपि विशिष्य साध्यं नास्ति। अतः गुरुभूतं सूत्रद्वयं न करणीयम् इति सिद्धं खलु। तस्मात् प्रातिपदिक संज्ञा अपि सिद्ध्यति, पदत्वं च सुलभम् इति नैयायिकस्य आशयः। अत्र वैयाकरणस्य तं प्रति समाधानं त्वदुक्तन्यासरीत्या प्रत्येकं वर्णानां सुबन्त तिङन्त भिन्नत्वात् तत्रापि प्रातिपदिक संज्ञा स्यात्। ततः सुबाद्युत्पत्तिश्च स्यात्। तद्वारणार्थम् अर्थवदिति अपेक्षितमेव। तव मते समासे विशिष्टशक्त्यभावात् तिङन्त भिन्नत्वेपि सुबन्त भिन्नत्वेपि अर्थवत्वाभावात् प्रातिपदिक संज्ञायाः अप्राप्त्या विध्यर्थमेव समासश्च इति न्यासान्तरमपि नियमार्थत्वाभावात् वाक्यस्य संज्ञा दुर्वारा एव। तादृश समुदाये प्रातिपदिक संज्ञा रूप कार्य विधानमेव समासे अर्थवत्वस्य अनुमापकम्। समासः अर्थवान् प्रातिपदिकत्वात् यन्नार्थवत् तन्न प्रातिपदिकं यथा भूसत्तायाम् इत्यादौ अनुकार्य अनुकरणयोः अभेद विवक्षया अर्थवत्वाभावात् न प्रातिपदिक संज्ञा इत्यनुमान स्वरूपम् इति अनुमानेन तत्र समासः अर्थवान् भवति, तस्मादेव तत्र प्रातिपदिकत्वम् इति संसाधितम्। तत्र नैयायिकेन न्यासान्तरेण यः प्रयासः कृतः प्रातिपदिकत्व साधनाय स तु अयुक्तः एव, तत्सर्वम् अस्माभिः प्रतिपादितं। तस्य अति इति न्यासेन नाम भिन्नस्य प्रातिपदिक संज्ञा कर्तव्या इत्युक्ते वर्णोपि नाम प्रत्येकं वर्णस्यापि सुबन्त तिङन्त भिन्नत्वात् तत्रापि प्रातिपदिक संज्ञा स्यादिति महदनिष्टम् आपद्येत। अतः तद्वारणाय अर्थवदिति पदम् अपेक्षितमेव। तस्माद् अस्मदुक्तं नाम पाणिन्युक्त न्यास एव तत्र अपेक्षितः, स एव युक्ततरः इति अत्र आयाति। अधुना व्यपेक्षावादिमते दूषणान्तराणि अस्माभिः प्रदर्श्यन्ते। तत् प्रथमं भवति समासे एकार्थी भावस्य नाम एकार्थोपस्थिति जनकत्व रूपस्य स्वीकारे एव अवयवानां निरर्थकत्वात् तत्र विशेषणाद्यन्वयः न भवति इति सविशेषणानां वृत्तिर्न इत्यादि न्यायसिद्धम्। तथैव पदार्थ पदार्थेन अन्वेति न तु तदेकदेशेन इत्यादि व्युत्पत्तिरपि सिद्धा भवति। तव तु व्यपेक्षा सामर्थ्यात् सर्वमिदं वाचनिकमेव इति गौरवम्। यतोहि समासे एकार्थी भावः न स्वीक्रियते चेत् एतत् सर्वं वाचनिकं भवति। अस्माकं मते तु न तथा इति लाघवम्। द्वितीय आपत्तिः नाम दूषणं भवति द्वितीयं। व्यपेक्षावादिभिः भवद्भिः दण्डिनमानय इत्यादौ दण्डसम्बन्धिनः पुरुषस्य आनयन क्रियायां कर्मत्वमिष्टम् न तु दण्डे। अतः प्रत्ययानां सन्निहित पदार्थगत स्वार्थबोधकत्वम् इति न्यायस्य आश्रयेण कृतं वर्तते। तत्तु न सम्यक्। कुतः इत्युक्ते उपकुम्भम् अर्धपिप्पली इत्यादौ प्रत्ययस्य सन्निहित पदार्थगत स्वार्थबोधकता इति वक्तुम् अशक्यत्वात्। उपकुम्भ इत्यादि पदोत्तरं विभक्ति प्रत्ययस्य पूर्व पदार्थे असन्निहिते अन्वयात् व्यभिचाराच्च। अस्माभिस्तु पूर्वोक्त स्थले दोषवारणाय प्रत्ययानां प्रकृत्यर्थान्वित स्वार्थबोधकत्वम् इति व्युत्पत्तिः अंगीक्रियते। दण्डिन् इत्यत्र तद्धित प्रत्यय विशिष्टस्यैव प्रकृतित्वात् विशिष्टस्यैव अर्थवत्वाच्च ततः एव विभक्ति प्रत्ययस्य उत्पत्तेः अस्माकं मते नास्ति दोषः, भवन्मते तु वर्तते एव। किञ्च भवद्भिः व्यपेक्षावादिभिः
राजपुरुष इत्यत्र राजपदे लक्षणा उक्ता सा संबंधिनी संबंधे वा इति प्रश्नविकल्पः तिष्ठति। यतो हि सा लक्षणा संबंधिनी कर्तव्या वा संबंधे कर्तव्या वा इति। सा आद्ये विकल्पे संबंधिनी वक्तुं न शक्या। कुतः इत्युक्ते विवरणवाक्येन नाम राज्ञः पुरुषः इति विग्रहेण तद्विरोधात्। कुतः वृत्तिसमानार्थकवाक्यस्यैव विग्रहत्वात् वृत्तिविग्रहयोः समानार्थकता इति सिद्धान्ताच्च अन्यथा शक्तिनिर्णयः न स्यात्। अस्तु तर्हि द्वितीये संबंधे वक्तुं शक्यते वा सा लक्षणा इत्युक्ते नापि द्वितीये संबंधे सा वक्तुं शक्या। कुतः राजसंबन्धरूपपुरुषः इति अन्वय प्रसंगात् तादृशस्य अन्वयस्य अविवक्षितत्वात्। अतः भवद्भिः समासे विशिष्टा शक्तिः अंगीकर्तव्या एव लक्षणया किमपि साधयितुं न शक्यते इति अस्मदभिप्रायः। एवं तत्र दूषणान्तराणि उक्तानि व्यपेक्षा पक्षे। अधुना व्यपेक्षावादिनः वैयाकरणं प्रति आक्षेपः भवति, तत्प्रति पुनः समाधानञ्च वैयाकरणेन उच्यते, तन्निरूप्यते क्रमेण। अत्र व्यपेक्षावादी नैयायिकः एवम् आक्षिपति, त्वया राजपुरुष इत्यत्र राजपदे राजसंबंधिनी लक्षणा स्वीकारे विग्रहवाक्येन सह समानार्थत्वभंगापत्तिः दोषः इत्युक्तं खलु। भवतां मतेऽपि क्वचित् वृत्तिविग्रहयोः समान विशेष्य प्रकारक प्रतीतिजनकत्व रूपं समानार्थकत्वं न वर्तते, तद्यथा वैयाकरणः पाचकः इत्यादौ। तथा हि वैयाकरण इति पदस्य व्याकरणमधीते वेत्ति वा इति विग्रहः। एवं खलु। अत्र विग्रहवाक्यात् कीदृशः बोधः इत्युक्ते वर्तमानकालिकम् एककर्तृकं व्याकरणकर्मकम् अध्ययनम् इति व्यापारमुख्यविशेष्यकः बोधः भवति विग्रहवाक्यात्। तिङन्ते प्रकृतिप्रत्ययौ सहार्थं ब्रूतः तयोः प्रत्ययार्थः प्रदानम् इति न्यायस्य संकोचादप्रवृत्तेः अत्र न कर्तृविशेष्यकः बोधः। तद्धितवृत्तौ वैयाकरण इत्यत्र बोधः कथं भवति इत्युक्ते वर्तमान नाम इतः प्राग् विग्रहवाक्यात् कीदृशः बोधः इति निरूपितम्। अधुना तद्धितवृत्तौ सत्यां वैयाकरण इत्यत्र कथं बोधः इति निरूप्यते। वर्तमानकालिकः व्याकरणाध्ययनकर्ता इति कर्तृविशेष्यकः बोधः आयाति। अत्र वृत्तिविग्रहवाक्ययोः विशेषण विशेष्य भाव व्यत्यासरूपः समानार्थत्वभंगः स्पष्ट एव। अतः राजपुरुष इत्यादौ लक्षणा स्वीकारे समानार्थत्वभंगापत्तिं दोषमुक्त्वा समासे विशिष्टशक्तिः अंगीकरणीया इति भवतापि नाम एकार्थी भावम् अंगीकुर्वतापि न वक्तव्यम् इत्यर्थः व्यपेक्षावादिनः। अत्र वैयाकरणः हरिकारिकाम् आश्रित्य समाधत्ते आख्यातं तद्धितकृतोः यत्किञ्चिदुपदर्शकं गुणप्रधानभावादौ तत्र दृष्टो विपर्ययः इति। अयमर्थः कारिकायाः आख्यातं नाम तिङन्तं तद्धितकृतोः नाम तद्धितान्तकृदन्तयोः यत्किञ्चिदुपदर्शकं नाम यत्किञ्चिदर्थबोधकं तत्र अलौकिक विवरणवाक्ये गुणप्रधानभावादौ नाम विशेषणभावादौ विपर्ययः नाम व्यत्यासः दृष्टः लक्षितः भवति इति। ग्रन्थकारः स्वयमपि कारिकां व्याख्याति नाम कृद्वृत्त्योः अर्थबोधकं यदाख्यातं नाम तिङन्तं तस्य विशेषण विशेष्य भावे व्यत्यासः विवरणवाक्ये वृत्तौ च दृष्टः इति। तथा हि आक्षिकः इत्यादि तद्धितान्तस्य अक्षकारणक व्यापाराश्रयः अर्थः पाचक इत्यादि कृदन्तस्य पाकानुकूल व्यापाराश्रयः अर्थः तथा कुंभकार इति कृदन्तस्य कुंभोत्पत्त्यनुकूल व्यापाराश्रयः इति अर्थः। अत्र सर्वत्र आश्रय विशेष्यकः बोधः भवति। तद्विव्रीयमाण वाक्यानि तु अक्षयैः दिव्यति, पाकं करोति, कुंभं करोति इत्यादीनि। अत्र सर्वत्र देवनानुकूला भावना, उत्पत्त्यनुकूला भावना इत्यादि भावना विशेष्यकः बोधः वर्तते। अत्र अलौकिक विग्रहवाक्ये वृत्तिजन्य बोध समान विषयक बोधजनकत्व रूप विग्रहत्व साधनाय ईषत् विशेष्य विशेषण भाव व्यत्यासः अंगीक्रियते। तेन वृत्ति विग्रहयोः समानार्थता भंगापत्ति रूप दोषः वारयितुं शक्यते।
अतः समासादौ विशिष्टा शक्तिः अंगीकरणीया एव। अनया रीत्या व्यपेक्षावादिनः वैयाकरणं प्रति यः आक्षेपः आसीत् तस्य समाधानम् उक्तम्। अधुना एकार्थीभाव समर्थने युक्ति प्रदर्शनं ग्रन्थकारेण क्रियते। तत्र नैयायिकः पुनः आक्षिपति यत् रथंतर इत्यादि स्थले विशिष्ट शक्तिसत्वात् एकार्थीभाव स्वीकारे रथेन तरति इति विग्रहात् रथकरणक तरण कर्तृत्वं रथिकस्यापि वर्तते, अतः तस्यापि बोधो भवतु, तस्यार्थस्यापि विशिष्टत्वात् इति चेत् न। एकार्थीभाव स्वीकृतेपि न तादृशः बोधः। यतोऽत्र रूढियोगार्थम् अपहरति इति न्यायेन न रथिकस्य बोधः अपितु सामविशेषस्यैव। अतः नायं दोषः अस्मत्पक्षे, व्यपेक्षापक्षे तु स्यान्नाम। किंच व्यपेक्षापक्षे राजपुरुष इत्यादौ यथा प्रत्येक पदार्थोपस्थितौ आकांक्षया विशिष्टार्थबोधः तथा पंकज शब्देपि विशिष्टार्थ प्रत्ययोत्पत्त्या रूढेः उच्छेदः स्यादिति यद्दूषणं तत्तु अस्माकम् एकार्थी भाववादिनां विशिष्ट शक्ति साधने भूषणमेवेति। एवंच वृत्तिषु विशिष्ट शक्तिः अस्ति एव इति अंगीकर्तव्या। अत्र नैयायिकस्य पुनः प्रश्नः, वृत्तौ विशिष्ट शक्ति स्वीकारे पंकजादि पदे अवयवार्थ प्रतीतिः न स्यात्। कमलादि पदेभ्यः यथा पुष्प विशेष बोधः तथा समुदाय शक्त्यैव पंकजादि पदात् पुष्प विशेष इत्येव बोधः इति वक्तव्यम् इति। अत्र नैयायिकं प्रति समाधानमुच्यते वैयाकरणेन। जहत् स्वार्थात् तत्रैव यत्र रूढिर्विरोधिनी इति अभियुक्तैः उक्तत्वात् यत्र रूढेः विरोधः वर्तते वृत्तौ तत्रैव जहत् स्वार्थः वृत्तिः। पंकजादि पदे तु अवयवार्थ संवलित समुदायार्थः नाम वृत्त्यर्थः, तेन अत्र अजहत् स्वार्थः वृत्तिरेव। अवयवार्थ संवलितः विशिष्टार्थः पंकजपदस्य इति विशेषः। अवयवार्थ संवलितः विशिष्टार्थः पंकजपदस्य इति प्रसंगात् शब्दस्य चातुर्विध्यं निरूपयति ग्रंथकारः। किमित्युक्ते अवयवार्थ संवलितः समुदायार्थः अत्र वर्तते इति अनया रीत्या कश्चन विभागः अस्माभिः प्रथम प्रकरणे नाम शक्ति निरूपणे अपि तत्र प्रदर्शितमासीत्। नाम शब्दाः रूढाः योगरूढाः यौगिकाः यौगिकरूढाश्च भवन्ति, तदेव अत्र पुनः प्रसंगात् स्मारयति ग्रंथकारः। नाम अवयवार्थ संविलितः विशिष्टार्थ इति इत्यादि रीत्या पदस्य चातुर्विध्यं वर्तते। तत्र रूढः योगरूढः यौगिकः यौगिकरूढश्च इति चातुर्विध्यं प्रदर्शितं। तत्र एकैकस्य लक्षणम् उक्त्वा तस्य उदाहरणमपि कथयति। अवयवार्थम् अनपेक्ष्य समुदाय शक्ति मात्रेण अर्थबोधकत्वं रूढत्वं। नाम यत्र अवयवार्थस्य अपेक्षा नास्ति, समुदाय शक्ति मात्रेण अर्थबोधकत्वं वर्तते, तन्नाम रूढत्वं। यथा रथंतरम् इत्यादि शब्दाः। अत्र समुदायात् सामवेद मंत्र विशेष बोधः रथकरणक तरण कर्तृरूपस्य अवयवार्थस्य अत्र अप्रतीतिरेव। ततः अवयवार्थ संवलित समुदायार्थः यत्र वर्तते तत्र योगरूढः इति व्यवहारः। यथा पंकजादि शब्दाः, अत्र समुदायस्य पद्मरूपः अर्थः कर्तृरूपस्य अवयवार्थस्यापि रूढ्यर्थेन सह अविरोधः इति। तस्मात् अवयवार्थ संवलित समुदायार्थः अत्र वर्तते। अन्यत्र अवयवशक्त्यैव अर्थबोधकत्वं यत्र वर्तते तत्र यौगिकत्वम् इति स्वीकार्यम्। यथा पाचकः पाठकः इत्यादौ पाककर्ता इति कर्तृर्थे पचधातोः नुल् प्रत्ययः, पाठकः इत्यत्र पठधातोः नुल् प्रत्ययः। तत्र योगशक्त्या तावत् नाम अवयवशक्त्या अर्थबोधकत्वमस्ति। अवयवशक्त्या समुदायशक्त्या च अर्थबोधकत्वं यस्मिन् शब्दे सः यौगिकरूढशब्दः इति। यथा मण्डपः इत्याद्युदाहरणमस्य वक्तुं शक्यते। अत्र मण्डपान कर्तृपरः मण्डपशब्दः एवं ग्रहविशेषपरः अपि मण्डपशब्दः उदाहरणत्वेन स्वीक्रियते। अनया रीत्या प्रसंगोपात्तं पदस्य चातुर्विध्यं भवति, तदपि निरूपितम्। अधुना व्यपेक्षापक्षे यद्दूषणं वर्तते तद्वृत्तौ शक्तिसाधकम् इति अस्मन्मते भूषणमिति यदुक्तमासीत् तस्य किञ्चित् विस्तरेण अधुना विवेचनं क्रियते।
वृद्धैः कृतं व्यपेक्षा सामर्थ्य दूषणं विशिष्ट शक्ति साधकम् इति निरूपयितुं ग्रन्थकारः तत्र कारिकाम् उद्धरति। या कारिका भूषणसारेपि नाम भट्टोजि दीक्षित निर्मिता या कारिका वर्तते सा तत्र भूषणसारे व्याख्याता तामेव अधिकृत्य कथयति समासे खलु भिन्नैव शक्तिः पंकज शब्दवत् इति। अयमर्थः अस्याः पंकजादि शब्दे योगार्थ मात्रांगीकारे शैवालादेरपि ततः बोध स्यात्। अतः अवयव शक्त्यतिरिक्ता पद्मत्वावच्छिन्न निरूपिता समुदाय शक्तिः यथा अंगीक्रियते तथा वर्तावपि समुदाय शक्तिः स्वीकार्या इति अस्याः कारिकायाः आशयः, कारिकांशस्य आशयः। एवमेव एकार्थी भाव स्वीकारे लाघवमपि भवति इति वृद्धोक्तं प्रदर्शयति। वृद्धोक्तम् इत्युक्ते दीक्षितादिभिः यदुक्तं बहूनां वृत्तिधर्माणां वचनैरैव साधने स्यान्महद्गौरवं तस्मादेकार्थी भाव आश्रितः इति। अत्रापि एवमर्थः ज्ञातव्यः। वृत्तेः धर्माः तत्र उक्तं खलु बहूनां वृत्तिधर्माणाम् इत्युक्ते वृत्तेः धर्मः इत्युक्ते के धर्मः इत्युक्तौ विशेषणस्य असम्बन्धः लिङ्गसङ्ख्याद्य सम्बन्धश्च विशेषणवतां पदानां वृत्तिः न भवति इत्यादयः। नाम वृत्तेः ये धर्मा विशेषणस्य असम्बन्धः लिङ्गसङ्ख्यादि असम्बन्धश्च तत्र विशेषणवतां पदानां वृत्तिः न भवति इति ये धर्माः उक्ताः ते व्यपेक्षा सामर्थ्य अंगीकारे ते सर्वेपि धर्माः सविशेषणानां वृत्तिर्न वृत्तस्य विशेषण योगो न इत्यादिभिः वचनैः साध्या इति प्रथमार्धस्य अर्थः। एकार्थी भाव रूप विशिष्ट शक्ति स्वीकारे ते धर्माः समेपि तन्महिम्ना नाम एकार्थी भाव महिम्ना स्वतः सिद्धा भवन्ति इति तदर्थे वचनानि न करणीयानि इति लाघवम्। तस्मादेव उक्तं स्यान्महद्गौरवं तस्मात् नाम वचनैरेव साधने बहूनां वृत्तिधर्माणां महद्गौरवं स्यात् तस्माद् एकार्थी भावः आश्रितः। एवञ्च एकार्थी भाव आश्रयणे तु सहसः अर्थः नाम ते धर्माः ये उक्ताः सर्वेषामपि एकार्थी भाव महिम्ना लाभः भवति इति लाघवम्। तस्माद् व्यपेक्षा सामर्थ्यं वाक्ये एव भवति वृत्तौ तु एकार्थी भावः इति व्यवस्था भाष्यकार सम्मता वर्तते। तदुक्तं समर्थसूत्र भाष्ये भाष्यकारेण किं समर्थं नाम पृथगर्थानाम् एकार्थी भावः समर्थवचनं क्व पुनः पृथगर्थानि क्व एकार्थानि वाक्ये पृथगर्थानि राज्ञः पुरुषः इति समासे पुनः एकार्थानि राजपुरुष इति। अत्र समासे पुनः एकार्थानि राजपुरुष इत्यादिना एकार्थी भावः समासादि वृत्तिषु भवति वाक्ये तु पृथगर्थानि एव नाम व्यपेक्षा रूप सामर्थ्यमेव वर्तते इति स्पष्टं कंठतः भाष्यकृता उक्तम्। अधुना व्यपेक्षा पक्षे दूषणान्तरमपि सूचयति ग्रन्थकारः। तत्रैव भूषणकारस्य या कारिका वर्तते भूषणसारे या व्याख्याता तामेव अधिकृत्य सा च कारिका चकारादि निषेधोऽथ बहुव्युत्पत्तिभञ्जनं कर्तव्यं ते न्यायसिद्धं त्वस्माकं तदिति स्थितिः इति। नाम व्यपेक्षा सामर्थ्य स्वीकारे वाच्ये इतरेतर योगाद्यर्थं प्रयुज्यमान चकारादि निपातानां वृत्तौ निषेधः वचनेन कर्तव्यः। तत्र पदानां स्वार्थमात्र बोधकत्वात् इति यथा घटश्च पटश्च इत्यत्र वृत्तौ साहित्य सह विवक्षा द्योतक चकार निषेधः वक्तव्यः। घन इव श्याम इत्यादौ सादृश्य द्योतकः इव शब्दः वाक्ये वर्तते तस्य वृत्तौ घनश्याम इत्यादौ निषेधः वचनेन वक्तव्यः। अस्माकं तु एकार्थी भाव महिम्नैव साहित्याद्यवच्छिन्ने एव शक्ति स्वीकारात् तेषाम् अर्थानां न्यायतः सिद्धे उक्तार्थानाम् अप्रयोगः इति न्यायात् वृत्तौ चादीनाम् अप्रयोग एव इति। तथा बहुव्युत्पत्तिभञ्जनं नाम चकारादि निषेधोऽथ इत्यस्य विवरणमुक्तम्। अधुना बहुव्युत्पत्तिभञ्जनम् इति कीदृश व्युत्पत्तिभञ्जनम् इत्युक्ते अषष्ठ्यर्थ बहुव्रीहौ प्राप्तोदक इत्यादौ व्यपेक्षा सामर्थ्याङ्गीकारे पदानां स्वार्थमात्रे स्थितानाम् आकांक्षादिवशात् अन्वये कृते प्राप्तिकर्तृभिन्नमुदकम् इत्यर्थे ज्ञाते तत्सम्बन्धि ग्रामे लक्षणायामपि उदककर्तृक प्राप्तिकर्म ग्राम इत्यर्थस्य अलाभे प्राप्त इत्यत्र तप्रत्ययस्य गत्यर्थाकर्मक इत्यादि सूत्रेण विहितस्य कर्तृर्थकस्य
कर्मण्यर्थे लक्षणायां स्वीकृतायां नामार्थयोः अभेदः संसर्गः इति न्यायात् उदकाभिन्नं प्राप्तिकर्म इत्यर्थः स्यात्। उदककर्तृक प्राप्तिः इत्यर्थे तु नामार्थयोः अभेदान्वयः इति व्युत्पत्तेः भङ्गः स्यात् इति दोषः। एकार्थी भाव स्वीकर्तॄणाम् अस्माकं मते तु वृत्तौ व्यपेक्षानङ्गीकारात् समासस्य एकपदरूपत्वात् विशिष्टार्थबोधकत्वाच्च नामार्थद्वयाभावात् न व्युत्पत्तिभञ्जनं न वा काचिद् अनुपपत्तिलेश इति सर्वं सुस्थम्। एवं अनेन प्रबन्धेन समासे विशिष्टशक्तिस्वीकारः एकार्थीभावरूपः भाष्यकारादि सम्मतः इति ग्रंथकारः भाष्यादि प्रामाण्य प्रदर्शन पुरस्सरं संग्रहेण प्रत्यपादयत्। अनया रीत्या अस्मिन् पाठे मुख्यांशत्वेन अस्माभिः ये अधिगताः विषयाः नाम व्यपेक्षावाद खण्डनं, तन्मध्ये व्यपेक्षावादिनः वैयाकरणान् प्रति आक्षेपः, तदाक्षेपस्य समाधानं, ततः वैयाकरणानां स्वमत पोषणाय नाम एकार्थीभाव समर्थनाय भाष्यादि पर्यालोचनया तत्तत् प्रमाण पुरस्सरं सर्वोपि विषयः उक्तः। अधुना यद्यद् अधिगतं भवद्भिः तस्य सर्वस्यापि सारः पुनः कथ्यते। पाठारंभे पूर्वपाठोक्तस्य व्यपेक्षावाद समर्थनस्य स्मारणं कारयित्वा व्यपेक्षावाद खण्डनम् अस्मिन् पाठे कृतं विशिष्य। तथा हि समासे शक्त्यस्वीकारे अर्थवत्वाभावात् प्रातिपदिकत्वं न स्यात्, तत्र अर्थवत् सूत्रभाष्यं प्रमाणत्वेन प्रस्तुतं। ततः नैयायिकोक्तं न्यासान्तरकल्पनया अर्थवत्व साधक उपायान्तरस्यापि निरासः कृतः। किंच समासे शक्त्यस्वीकारे शक्यसम्बन्धरूपलक्षणायाः अपि असम्भवः तेन लाक्षणिक अर्थवत्वस्यापि असम्भवेन प्रातिपदिकत्वाभावात् समासस्य अपदत्वात् तस्य प्रयोगानर्हत्वं लोके इति दोषः प्रदर्शितः। समासे प्रातिपदिकत्व उपपादनाय प्रस्तावित उपायान्तरस्य च निरासः। व्यपेक्षावादिमते दूषणान्तराणि, व्यपेक्षावादिनः वैयाकरणं प्रति आक्षेपः, तत्समाधानं च एकार्थीभाव समर्थने युक्तिप्रदर्शनं, व्यपेक्षापक्षे दूषणं, वृत्तौ शक्तिसाधकम् इति निरूपणं विस्तरेण कृतं। तत्र बहूनां वृत्तिधर्माणां वचनैरेव साधने स्यान्महद्गौरवम्, तस्मात् एकार्थीभावाश्रित इति कारिकाम् अधिकृत्य वृत्तिधर्माणां बहूनां वचनै साधने नाम वक्तव्ये महद्गौरवं भवति। एवं चकारादि निषेधोत बहुव्युत्पत्तिभञ्जनम् इत्यादि कारिकया तत्र चकारादि निषेधः वक्तव्यः। बहुव्युत्पत्तिभञ्जन रूपदोषः नाम पदार्थ पदार्थेन अन्वेति न तु तदेकदेशेन इत्यादि व्युत्पत्तीनां भञ्जनमपि भवति इति अनया रीत्या अनेके सन्ति दोषाः व्यपेक्षापक्ष स्वीकारे। तस्मात् समासे विशिष्टा काचित् शक्तिः एकार्थीभाव सामर्थ्य रूपा अवश्यमभ्युपेया इति निरूपणेन समाप्तोऽयं पाठः। अनेन